श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अथ त्रयोदशं तत्सिद्ध्यधिकरणम्। अस्मिन् शास्त्रे तत्सिद्धिपेटिका इति नाम्ना एतानि षड् अधिकरणानि प्रसिद्धानि। अत्र एकं सूत्रं वर्तते, तत्सिद्धि जाति सारूप्य प्रशंसा इत्यारभ्य एकं सूत्रं, सम्पूर्णं सूत्रं। परन्तु व्याख्यान सौकर्याय तत्सिद्धि इति एकम् अंशम् आदाय तत्र निरूपणीयः विषयः उच्यते। एवं जाति सारूप्यम् इत्यादिकं निमित्तमादाय निरूपणं क्रियते। एकस्यैव सूत्रस्य विभागं कृत्वा अधिकरणरचना क्रियते। अत्र निमित्तम् इत्युक्ते कस्य निमित्तं? कश्चन विषयः ज्ञातव्यः वर्तते। शास्त्रे वृत्तिः इति उच्यते, अर्थात् शक्ति लक्षण अनयोः वृत्तिः इति संज्ञा। क्वचित् शक्तिवृत्तिः भवति, क्वचित् लक्षणावृत्तिः भवति। अस्मिन्नेव शास्त्रे गौणीवृत्तिः इति काचन वृत्तिः निरूप्यते। पश्यन्तु, गंगायां घोषः इत्यत्र गंगा शब्दस्य तीरम् अर्थः उच्यते। कया वृत्त्या उच्यते? शक्त्या वा लक्षणया वा? लक्षणया उच्यते। तर्हि लक्षणावृत्तिः तत्र अङ्गीकृता भवति। तदपेक्षया भिन्ना भवति गौणीवृत्तिः। अर्थात् पश्यन्तु, लक्षणा इत्युक्ते का अस्ति? शक्य संबन्धः लक्षणा इत्युच्यते। गंगा शब्दस्य गंगा प्रवाहः शक्यार्थः। तादृश प्रवाहस्य संबन्धी अस्ति तीरम्। तर्हि शक्य संबन्धः तत्र भासते चेत् तत्र लक्षणावृत्तिः इत्युच्यते। गौणीवृत्तौ तु तादृश शक्य संबन्धः न भासते, किन्तु शक्यवृत्ति गुण सजातीय गुणः क्वचित् भासते। एवं रूपेण इतोपि संबन्धः सुदीर्घः भवति। साक्षात् शक्य संबन्धः भासते इति न अर्थः। उदाहरणं किञ्चित् वदामि। सिंहः मानवकः इति शब्दप्रयोगः, वाक्यप्रयोगः लोके दृश्यते। तस्य कः अर्थः? ज्ञायते वा? सिंहो देवदत्तः इत्यस्य कः अर्थः? लोके एतादृश वाक्यप्रयोगः दृश्यते। मानवः अर्थात् सिंहगत शौर्यं यद् वर्तते, सिंहगतं यद् शौर्यं, तादृश शौर्यवान् इत्यर्थे लोके उपयुज्यते इत्यर्थः। सिंह इव मानवकः इत्युक्तेपि तादृशः अर्थः एव भासते, परन्तु तत्र सादृश्यं प्रतियोगिविधया भासते इति भेदः। भवतु, अत्र मया किं वक्तुम् इष्यते इत्युक्ते, लक्षणा चेत् सिंहो मानवकः इत्यत्र सिंहशब्दः मानवकं बोधयति, शक्त्या तु न बोधयति। कुतः? सिंहशब्दस्य पञ्चास्यः स एव अर्थः, न तु मानवकः। अथापि सिंहशब्देन मानवकः उच्यते चेत् लक्षणया वक्तव्यं। लक्षणया चेत् तत्र कीदृश अर्थः बोधः भवति इत्युक्ते सिंहसम्बन्धी इत्येव अर्थः भवति, न तु सिंहगत शौर्य सजातीय शौर्यवान् इत्यर्थः न भवति। पश्यन्तु, सिंहसम्बन्धी इत्यर्थापेक्षया सिंहगत गुण सजातीय गुणवान् इत्यत्र अर्थः अन्यः एव भासते। भेदः सम्यक् ज्ञातः वा अधुना?
सिंह संबंधी इति उच्यते चेत् सः सम्बन्धः यः कोऽपि भवितुमर्हति। यथा गंगा शब्दस्य गंगा संबंधी तीरमर्थः इति गृहीतः चेत् सः सम्बन्धः यः कोऽपि भवति। तद्वत् सिंह शब्दस्य लक्षणया मानवके प्रयोगः चेत् तदानीम् एतावानेव अर्थः लभ्यते। कः अर्थः? सिंह संबंधी मानवकः इत्येव अर्थः लभ्यते। तत्र कीदृशः सम्बन्धः वर्तते इति तु अस्माभिः एवं रीत्या वक्तुं न शक्यते। सिंहगत गुण सजातीय गुणवान् इत्यादिकं नैव भासते। तत्र सिंह संबंधी इत्येव भासते। लक्षणया यदि सिंह शब्दस्य मानवके प्रयोगः क्रियते तदानीं तादृशः एव सिंह संबंधी अयम् इत्येव अर्थः लभ्यते। यदि अस्माकं सिंहगत क्रूर सजातीय क्रूरवान् इति वा सिंहगत पराक्रम सजातीय पराक्रमवान् इत्यर्थः अपेक्षितः तर्हि लक्षणया अपि तादृश अर्थलाभः न भवति। तादृशस्थले गौणीवृत्तिः इति स्वीक्रियते। अधुना लक्षणायाः गौणीवृत्तेः प्रयोजनभेदः अवगतः वा? अत्र षट्सु अधिकरणेषु गौणीवृत्तिः एव निरूप्यते। गौणीवृत्त्याश्रये तत्र निमित्तानि बहूनि भवन्ति, तानि अत्र निरूप्यन्ते। आदौ प्रथमम् अधिकरणं तत्सिद्ध्यधिकरणम् इति निरूप्यते। अत्र संगतिः काचन वक्तव्या। पूर्वस्मिन् अधिकरणे वैश्वानराधिकरणे 12 कपाल यागः द्रव्यकयागः विहितः। तदनन्तरम् अष्टाकपाल इत्यादि शब्दानां कर्मनामधेयत्वं वा गुणविधायकत्वं वा अथवा कर्मनामधेयत्वं वा इत्यादि विचारं कृत्वा केवल स्तुतिपरत्वं साधितम्। तद्वत् अत्रापि यजमानः प्रस्तरः इति वाक्यं विषयत्वेन स्वीकृत्य तत्र विद्यमान यजमान शब्दस्य अथवा प्रस्तर शब्दस्य कः अर्थः? नामधेयत्वं वा तस्य शब्दस्य अथवा प्राशस्त्य बोधकत्वं वा गुणविधायकत्वं वा इति विचारः क्रियते। सिद्धान्ते प्राशस्त्यम् अनेन शब्देन बोध्यते इति निरूप्यते। तर्हि पूर्वाधिकरणेन अस्य अधिकरणस्य का संगतिः भवितुमर्हति? पूर्वाधिकरणे सिद्धान्तः कः उपस्थापितः स्मर्यते वा? द्वादश कपालादि शब्दैः किमुक्तम्? प्राशस्त्यमुक्तम्। तद्वदेव अत्रापि प्राशस्त्यमेव निरूप्यते यजमान प्रस्तरादि शब्दानाम् इति कृत्वा पूर्वाधिकरणेन अस्य अधिकरणस्य दृष्टान्त संगतिः वर्तते। त्रयोदशाधिकरणम् आरचयति। यजमानः प्रस्तरोत्र गुणो वा नाम वा स्तुतिः सामानाधिकरण्येन स्यादेकस्यान्यनामता गुणो वा यजमानोस्तु कार्ये प्रस्तरलक्षिते अंशांशित्वाद्यभावेन पूर्ववत् नात्र संस्तुतिः अर्थभेदादनामत्वं गुणश्चेत् प्रह्रियेत सः यागसाधकता द्वारा विधेय प्रस्तरस्तुतिः। इदम् आम्नायते यजमानः प्रस्तरः इति। तत्र यजमानस्य प्रस्तरशब्दः नामधेयं प्रस्तरस्य वा यजमानशब्दः नामधेयम् इति प्रथमः पूर्वपक्षः। यागे प्रस्तरः इति उच्यते। अस्माकं स्मार्तकर्मसु अपि तथैव वर्तते। आदौ भूमौ किञ्चित् बर्हिषि संस्थाप्य तदुपरि प्रस्तरः आसाद्यते। तदुपरि एव सृगादि स्थाप्यते। तर्हि सृगादिधारणमेव प्रस्तरस्य कार्यमस्ति। तत्रैव संशयः। यजमानः प्रस्तरः इति वाक्यमस्ति।
तत्र यजमानशब्देन कीदृशः अर्थः बोध्यते प्रस्तरशब्देन वा इति प्रश्नः। तदानीं पूर्वपक्षी कथयति यजमानस्य प्रस्तरशब्दः नामधेयं, यजमानस्यैव प्रस्तरः इति नामधेयम्, अथवा प्रस्तरस्यैव वा यजमानः, अयं प्रस्तरः यजमानः इति नामधेयम् इति। कुतः एवम् उच्यते? कुतः इत्युक्ते यदि अत्र यजमानरूपगुणः कर्ता विधीयते अथवा प्रस्तररूपगुणः विधीयते चेत् सामानाधिकरण्यं न भवति, समानार्थबोधकत्वं समानविभक्तिकत्वं न युज्येत। किमिव? उद्भिदा यागेन इत्यादाविव सामानाधिकरण्यात् इत्येकः पक्षः। पश्यन्तु, उद्भिदा यजेत इत्यत्र उद्भिद शब्देन यदि गुणः विधीयते तर्हि सामानाधिकरण्यं नोपपद्येत। अतः उद्भिदा इत्यत्र नामधेयत्वम् अङ्गीकृतं सिद्धान्तिना। तद्वदेव अत्रापि यदि यजमानः कर्तृत्वेन अत्र विधेयः अथवा प्रस्तरः विधेयः तर्हि उभयोः सामानाधिकरण्यं नोपपद्येत। तस्मात् नामधेयत्वम् अङ्गीकर्तव्यम्। अर्थात् यजमानस्यैव प्रस्तरः इति अधुना संज्ञा अथवा प्रस्तरस्यैव यजमानः इति संज्ञा इति प्रथमः पूर्वपक्षः। अयं पक्षः अवगतः वा? किं श्रूयते? अवगतः। इतः परं द्वितीयः पूर्वपक्षः, गुणविधिः इति अपरः पक्षः। तदापि यजमानकार्ये जपादौ प्रस्तरस्य अचेतनस्य सामर्थ्याभावात् गुणत्वं नास्ति। पश्यन्तु, अत्र गुणविधिः इति द्वितीयः पूर्वपक्षः आरब्धः, परन्तु कीदृशगुणः विधीयते? प्रस्तरविषये यजमानकार्ये प्रस्तरः विधीयते इति पक्षः। कथम्? आदौ यजमानकार्ये प्रस्तरः विधीयते, यजमानेन यद्यत् कर्तव्यं वर्तते तत्र प्रस्तरविधानम् एवम् अस्तु इति चिन्त्यते। द्वितीयपूर्वपक्षे तु गुणः विधेयः। गुणः विधेयः इत्युक्ते तत्र प्रकारद्वयं सम्भवति। प्रस्तरकार्ये यजमानः विधीयते, प्रस्तरेण यत् कर्तव्यं सृग्धारणादिकं तत्र यजमानः विधीयते कर्तृत्वेन इति वा वक्तुं शक्यते। अथवा यजमानस्य यत् कार्यं तादृशकार्ये प्रस्तरः विधीयते, यजमानेन कर्तव्यं यत् कार्यं तत् सर्वं प्रस्तरेण कर्तव्यम् इत्यपि वक्तुं शक्यते। उभयोर्मध्ये कः पक्षः ग्राह्यः? पक्षद्वयं सम्यक् गृहीतं वा? किं श्रूयते न वा? श्रूयते। पक्षद्वयं गृहीतं वा? द्वितीयपूर्वपक्षे किं वक्तुं सः अभिप्रेयते इति ज्ञातं वा? नाम पुनः एकवारं वदामि वा? अवश्यं। पश्यन्तु, यजमानः प्रस्तरः इत्यत्र गुणविधानम् अङ्गीक्रियते। गुणविधानम् इत्युक्ते दध्ना जुहोति इत्यत्र यथा दधि विधीयते करणत्वेन तद्वत् अत्र करणत्वेन विधानं न सम्भवति। कुतः न सम्भवति? अत्र यजमानेन प्रस्तरेण इत्यादि तृतीया विभक्तिः नास्ति, द्वितीया विभक्तिरपि नास्ति, उद्देश्यं किञ्चित् तत्र निरूप्यते इति वक्तुम्। अतः प्रथमा विभक्तिः अस्ति इति कृत्वा गुणः विधीयते चेत् कीदृशगुणः विधातुं शक्यः इत्युक्ते कर्ता। पश्यन्तु, गुणविधाने एकैकस्यापि स्वरूपस्य अवगमनार्थं विभक्तिः उपयुक्ता भवति। कथम्? अधिकरणरूपगुणः विधीयते चेत् का विभक्तिर्भवति?
सप्तमी सप्तमी करणरूपगुणः दध्यादि करणादिकं विधीयते चेत् तदानीं का विभक्तिः भवति? तृतीया तृतीया भवति। कर्ता विधीयते चेत् का विभक्तिः भवितुमर्हति? दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वर्तते। यद्यपि तत्र स्वर्गकाम शब्दस्य स्वर्गरूपसाध्यमर्थः अथापि कामः इत्यत्र प्रथमाविभक्त्यन्तपदमस्ति इति कृत्वा कामनावानेव कर्ता इति लभ्यते। तर्हि कर्तृरूपगुणविधायकवाक्ये कर्तृरूपगुणविधायकविभक्तिः का भवति? प्रथमा विभक्तिर्भवति। प्रकृतस्थले का विभक्तिः अस्ति? यजमानः प्रस्तरः इत्यत्र प्रथमा तर्हि अस्माभिः एतावता इदम् अवगतम्। अत्र गुणः विधीयते इत्युक्ते कीदृशगुणः विधीयते? कर्तृरूपगुणः विधीयते इति अवगतम्। तत्र क्लेशो नास्ति। कुतः? प्रथमा विभक्तिरेव अस्ति इति कृत्वा। सम्यक् ज्ञातं वा? अधुना अग्रे पश्यन्तु। यजमानः इत्यपि प्रथमान्तं पदं, प्रस्तरः इत्यपि प्रथमान्तं पदं। तर्हि उभयोर्मध्ये यः कश्चित् कर्तृत्वेन विधीयते इति ज्ञातम्। उभयोर्मध्ये कः विधीयते इति तु न निश्चीयते, एतावता न निश्चितम्। इतः परं विचारं कृत्वा सः विषयः साधनीयः। अत एव आदौ विचारः प्रवर्तते। पश्यन्तु, उभयोर्मध्ये कश्चन गुणः कर्तृत्वेन विधीयते, कश्चन विधीयते। यजमानः वा विधीयते कर्तृत्वेन, प्रस्तरः वा। एतावता यदुक्तं तत्सर्वं सम्यक् अवगतं वा? तर्हि पश्यन्तु, प्रस्तरशब्देन प्रस्तरस्य यत् कार्यं, प्रस्तरस्य कार्यम् इत्युक्ते किं कार्यं भवति? सृगादि पात्रधारणं तत्रैव किल स्थाप्यते अस्माभिः। प्रस्तरे एव किल पात्राणि स्थाप्यन्ते। तर्हि प्रस्तरः किं करोति? पात्राणि धरति। तर्हि सृगादि पात्रधारणमेव प्रस्तरस्य कार्यं वर्तते। सम्यक् अस्ति वा? तर्हि तादृश प्रस्तरकर्तव्य कार्योद्देशेन यजमानः विधीयते कर्तृत्वेन। तर्हि कः अर्थः लब्धः भवति? यजमानेन प्रस्तरेण यत् कार्यं कर्तव्यं सृगादिधारणं तत् कर्तव्यम् इत्यर्थः भवति। सम्यक् अस्ति वा? अवगतम्। तर्हि अत्र कः विधीयते? यजमानः विधीयते। किमुद्देशेन विधीयते? प्रस्तरशब्देन लक्षितं यत् प्रस्तरकार्यं, प्रस्तरशब्दस्य तु प्रस्तरः इत्येव अर्थः। अतः प्रस्तरशब्देन अस्माभिः किं लक्ष्यते? कार्यं लक्ष्यते। प्रस्तरकर्तव्यं यत् कार्यं तद् लक्ष्यते। तर्हि प्रस्तरशब्देन उद्देश्यं लब्धं भवति। किं तदुद्देश्यं? प्रस्तरेण कर्तव्यं कार्यं, तदुद्देशेन यजमानः कर्तृत्वेन विधीयते इति वक्तुं शक्यते। अयं प्रकारः सम्यक् गृहीतः वा? गृहीतः। एवमपि वक्तुं शक्यते, यजमानशब्देन यजमानकार्यं लक्षयित्वा, यजमानकार्यं किं? त्यागः, मन्त्रोच्चारणम् इत्यादि कार्यं तद् लक्षयित्वा, यजमानशब्दस्य यजमानः इत्येव अर्थः, अथापि अस्माकम् अर्थः अपेक्षितार्थलाभाय लक्षणावृत्तिं स्वीकृत्य यजमानशब्दस्य यजमानकार्यम् इत्यर्थः इति स्वीकृत्य तादृशकार्योद्देशेन प्रस्तरः विधीयते इत्यपि वक्तुं शक्यते। सम्यक् अस्ति वा अयं द्वितीयः पक्षः? तर्हि उभयोर्मध्ये कः पक्षः स्वीकर्तव्यः इति विचारः कर्तव्यः। कः पक्षः ज्यायः भवति, युक्ततरः भवति? प्रथमपक्षः। सम्यक्।
कुतः तथा उच्यते? अथ अर्थात् भवद्भिः किम् उच्यते? प्रस्तर शब्देन लक्षित प्रस्तर कार्योद्देशेन यजमानः कर्तृत्वेन विधीयते इति उच्यते। सम्यक् उक्तम्। किमर्थं स एव पक्षः ज्यायः, द्वितीयः पक्षः न ज्यायः इत्युच्यते? प्रस्तरेण इदं कार्यं प्रस्तरेण यजमानकार्यं कर्तुं न शक्यते, मन्त्रोच्चारणादिकं कर्तुं न शक्यते। तर्हि योग्यतां दृष्ट्वा अस्माभिः वाक्यार्थनिर्णयः क्रियते किल? स एव विषयः अत्र निरूपितः। आदौ पूर्वपक्षी किं कथयति? द्वितीयपूर्वपक्षे कर्ता विधीयते अत्र, परन्तु यजमानकार्योद्देशेन प्रस्तरविधानं न शक्यते वक्तुं। कुतः? प्रस्तरः अचेतनः, चेतनेन कर्तव्यं यद् मन्त्रोच्चारणादिकं तत्सर्वं न संभवति इति कृत्वा यजमानकार्योद्देशेन प्रस्तरविधानं न संभवति। तस्मात् किं वक्तव्यम्? अन्ततो गत्वा प्रस्तरशब्देन प्रस्तरकार्यं लक्षयित्वा तदुद्देशेन यजमानगुणः, यजमानकर्तृरूपगुणः विधीयते अस्मिन् वाक्ये इति वक्तव्यम् इति निरूपयति। अधुना सम्यक् अर्थः गृहीतः वा? द्वितीयपूर्वपक्षे निरूपितविषयः। अधुना अहं पङ्क्तिं पठामि, एतत् सर्वं बुद्धौ स्थापयित्वा पङ्क्तिः द्रष्टव्या। पश्यन्तु, गुणविधिः इति अपरः पक्षः, तदा अपि अर्थात् गुणविधिपक्षे अपि यजमानकार्योद्देशेन प्रस्तरविधानं न संभवति इति निरूप्यते। तदा अपि गुणविधित्वस्वीकारे अपि यजमानकार्ये जपादौ प्रस्तरस्य अचेतनस्य सामर्थ्य अभावात् गुणत्वं नास्ति। यजमानकार्योद्देशेन प्रस्तरविधानरूपगुणविधातकत्वं न वक्तुं शक्यते। तर्हि किं वक्तव्यं? प्रस्तरकार्ये, प्रस्तरकार्यं किं? सृग्धारणादौ यजमानस्य शक्तत्वात्, यजमानस्य तु अर्हता अस्ति, योग्यता अस्ति। प्रस्तरेण यत् कार्यं कर्तव्यं सृगादिधारणं तत् कर्तुं सः प्रभवति। अतः सृग्धारणादौ यजमानस्य शक्तत्वात् यजमानरूपगुणः विधीयते। सम्यक् अर्थः गृहीतः वा अधुना? पङ्क्त्यर्थः गृहीतः। अधुना पश्यन्तु, यजमानः प्रस्तरकार्योद्देशेन विधीयते इत्यत्र सामञ्जस्यमस्ति, अस्ति, सामर्थ्यं तस्य वर्तते इति निरूपितं। तावतापि न, इतोपि कश्चन लाभः वर्तते। वाक्यं कथमस्ति? यजमानः प्रस्तरः इति वर्तते। तस्मिन् वाक्ये यजमानपदम् आदौ वर्तते, अन्ते तु प्रस्तरशब्दः वर्तते। तर्हि प्रथम उपक्रमस्थ यजमानशब्दे लक्षणा अङ्गीकर्तव्या वा, अन्ते उपसंहारे विद्यमान प्रस्तरशब्दे लक्षणा वक्तव्या वा? कुत्र लक्षणा वक्तुं शक्या, योग्या भवति? प्रश्नः अवगतः वा? यजमाने प्रस्तरशब्दे कुतः? उपक्रमस्थत्वात् यजमानशब्दस्य प्राबल्यम् अस्ति। उपसंहारे अन्ते वर्तमानत्वात् प्रस्तरशब्दस्य दौर्बल्यम्। गुणे त्वन्याय कल्पना इति अस्माभिः कश्चन नियमः न्यायप्रकाशपठनकाले दृष्टः। गुणे अर्थात् गुणभूते दुर्बले अन्याय कल्पना लक्षणादि कल्पना युक्ता इति तस्य न्यायस्य अर्थः। तर्हि प्रस्तरशब्दे अधुना लक्षणा अंगीकृता, न तु यजमानशब्दे इति कृत्वा सोऽपि न्यायः अत्र रक्षितः भवति इति उच्यते। एवं सति इत्युक्ते प्रस्तरशब्दे लक्षणा अंगीकारे सति पश्चात् श्रुतस्य उपसंहारस्थस्य अन्ते विद्यमानस्य प्रस्तरशब्दस्य कार्यलक्षणकत्वे अपि प्रथमश्रुतः यजमानशब्दः
मुख्यवृत्तिर्भवति। यजमानशब्दस्य अधुना यजमानः इत्येव अर्थः, तत्र तु लक्षणं नास्ति। कुतः? प्रस्तरशब्देन प्रस्तरकार्यं लक्षयित्वा यजमानः किल विधीयते, तर्हि यजमानशब्दस्य यजमानः इत्येव अर्थः। तर्हि उपक्रमस्थ पदस्य शक्यार्थः रक्षितः भवति इति अपि अस्माकं कश्चन लाभः वर्तते। अयं विषयः सम्यक् गृहीतः वा? किमुक्तमिति गृहीतः। पुनः वदामि, पश्यन्तु। लक्षणा अंगीकृता, कुत्र अंगीकृता? यजमानशब्दे वा प्रस्तरशब्दे वा? प्रस्तरशब्दे। प्रस्तरशब्दे किमर्थं तथा लक्षणा अंगीकृता इति चेत् आदौ काचन युक्तिः उक्ता। भवद्भिरपि आदिकेशव महोदयेन उक्तं किल, सामर्थ्यं यजमानस्यैव वर्तते, मन्त्रोच्चारणादि प्रस्तरस्य नास्ति इति। सा युक्तिः प्रदर्शिता। प्रदर्श्य प्रस्तरशब्दे प्रस्तरकार्यं लक्षयित्वा प्रस्तरशब्देन तदुद्देशेन प्रस्तरकार्योद्देशेन यजमानः कर्तृत्वेन विहितः। आदिमा युक्तिः प्रदर्शिता। एवं स्वीकारे अन्यत् किञ्चित् प्रयोजनमस्ति इति पुनः आरब्धम्। किं तत् प्रयोजनम् इत्युक्ते, पश्यन्तु, यजमानशब्दे लक्षणा वक्तव्या वा प्रस्तरशब्दे लक्षणा वक्तव्या वा इति किल आदौ अस्माभिः विचारः कृतः। यजमानशब्दे यजमानकार्यं लक्षणीयं वा अथवा प्रस्तरशब्देन प्रस्तरकार्यं लक्षणीयं वा इति विचारः कृतः। सम्यक् अस्ति वा? तदनन्तरम् अस्माभिः किं कृतं? प्रस्तरशब्दे प्रस्तरशब्देन प्रस्तरकार्यं लक्षितम्। एतावत्पर्यन्तं सम्यक् गृहीतमस्ति किल? श्रूयते वा? गृहीतम्। तत्र किम् अधिकं प्रयोजनं? वदतु। द्वितीया युक्तिः इत्युक्ते तत्र अधिकं प्रयोजनं लभ्यते इति। किं तत् प्रयोजनम् इत्युक्ते, वाक्ये पदद्वयं वर्तते। यजमानशब्दः प्रथमं वर्तते, अन्ते वर्तते प्रस्तरशब्दः। उभयोर्मध्ये क्व लक्षणा स्वीकर्तव्या इति विचारः पुनः क्रियते चेत्, पश्यन्तु, उपक्रमस्थत्वात् अर्थात् आरंभे विद्यमानत्वात् तस्य किञ्चित् प्राबल्यमस्ति अन्ते विद्यमानापेक्षया। लक्षणाकरणम् अगत्या क्रियते। यदि अगत्या लक्षणां क्रियते तर्हि मुख्यभूते यजमानपदे लक्षणा कर्तव्या वा? मुख्यभूतत्वं कथं तस्य? प्रथमोपस्थितत्वात्, उपक्रमस्थत्वात्। एवं प्रस्तरशब्दस्य जघन्यत्वं, गौणत्वं कथम् इत्युक्ते अन्ते विद्यमानत्वात्। तर्हि लक्षणा कुत्र कर्तव्या इति प्रश्ने यजमानशब्दे लक्षणा न कर्तव्या, किन्तु अन्ते विद्यमान प्रस्तरपदे एव। कुतः? प्रस्तरशब्दः अन्ते वर्तते इति कृत्वा दुर्बलः। अधुना प्राबल्य दौर्बल्य विचारे नियामकं किम्? प्राबल्ये, यजमानशब्दस्य प्राबल्ये नियामकं किम्? उपक्रमोपसंहारः। उपक्रमस्थत्वं नियामकम्। उपक्रमसंहार न्यायः। तत्र उपक्रमस्थत्वं यजमानशब्दस्य प्राबल्ये कारणं, नियामकम्। इदं सम्यक् अवगतं वा? अवगतम्। तर्हि पूर्वं काचन युक्तिः प्रदर्शिता, तया च युक्त्या कश्चन निर्णयोऽपि गृहीतः। एवं निर्णये कृते अयमपि न्यायः सुरक्षितः। अयमपि न्यायः इत्युक्ते गुणे त्वन्यायकल्पना इति कश्चन न्यायः पठितः किल? लक्षणा चेत् गुणभूते एव लक्षणा वक्तव्या, न तु प्रधानभूते लक्षणा। गुणे तु अन्यायकल्पना इति कश्चन न्यायः पठितः किल? सोऽपि न्यायः अधुना रक्षितः। अन्यया युक्त्या सिद्धान्तः इत्युक्ते पूर्वपक्षी स्वकीयं पक्षं साधितवान्, साधयित्वा अन्यः कश्चन अतिरिक्तः लाभोऽपि लभ्यते इति प्रदर्शयति। अधुना सम्यक् अवगतं वा? अवगतम्। आदिकेशव महोदयेन अवगतं वा इति? तस्य शब्दः न श्रूयते। अवगतं, सम्यक्।
इदमेव अत्र उक्तं। पश्यन्तु, एवं सति पश्चात् श्रुतस्य प्रस्तरशब्दस्य कार्यलक्षणकत्वे अपि प्रथमश्रुतः यजमानशब्दः मुख्यवृत्तिर्भवति। न च अत्र एतावता द्वितीयः पूर्वपक्षः निरूपितः। पूर्वस्मिन् अधिकरणे स्तुतिपरत्वं गृहीतं द्वादश कपालादिशब्दानां, तद्वत् अत्रापि यजमानादिशब्दानां प्रस्तरस्तुतिपरत्वं वक्तव्यम् इति सिद्धान्ती कथयिष्यति, तन्मनसि निधाय खण्डयति। न च अत्र पूर्वन्यायेन स्तुतिः सम्भवति। कुतः न सम्भवति पूर्वन्यायेन इत्युक्ते, पूर्वस्मिन् अधिकरणे किमुक्तं भवता, द्वादश कपालस्य स्तुतिपरत्वम् अष्टाकपालादीनाम् उक्तं। तदपि कथं? शते पञ्चाशन्यायेन, अर्थात् द्वादश कपाले अष्टादश कपालत्वम् अष्टाकपालत्वम् अन्तर्भवति, अंशांशि भावः वर्तते। तद्वत् अत्र यजमानप्रस्तरयोः अंशांशि भावः अस्ति वा? प्रश्नः गृहीतः वा? नास्ति। तर्हि पूर्वाधिकरणन्यायेन स्तुतिपरत्वम् अत्र न सम्भवति। सम्यक् गृहीतं वा अयं पक्षः? अन्यैः अपि? न च अत्र पूर्वन्यायेन स्तुतिः सम्भवति। अष्टाकपाल द्वादशकपालयोः इव प्रस्तर यजमानयोः अंशांशित्व अभावात्। भवतु अंशांशित्व अभावेन पूर्वाधिकरणोक्त प्रकारेण स्तुतिपरत्वं न सम्भवति, अङ्गीकुर्मः। वायुर्वैक्षेपिष्टा देवता इत्यत्र तु तेषां वाक्यानां स्तुतिपरत्वं साधितं, तत्र अंशांशि भावः नास्ति। तद्वद् अत्रापि वक्तुं शक्यते किल? अर्थात् अन्येन प्रकारेण स्तुतिपरत्वं सम्भवति किल? कथञ्चित् स्तुतिपरत्वम् अस्ति चेत् अलं, पूर्वाधिकरणेन सादृश्यम् अत्र सम्पादयितुं शक्यते इति कदाचित् सिद्धान्ती कथयेत्। तदपि अत्र न सम्भवति इति पूर्वपक्षी कथयति। वायुर्वै क्षेपिष्ठा देवता ऊर्ध्वोऽवरुद्धि इत्यादिवत् स्तुतिः इति चेत् न, तथापि अत्र स्तुतिः न सम्भवति। कुतः? वायुर्वैक्षेपिष्टा देवता इत्यत्र स्तुतिबोधक क्षिप्रगामित्वादि अर्थप्रतिपादक शब्दाः तत्र आसन्। अत्र तु तादृश शब्दाः न वर्तन्ते। पश्यन्तु, क्षिप्रत्वादि धर्मवत् कस्यचित् उत्कर्षस्य अप्रतीतेः, तत्र क्षिप्रगामित्वम् उपस्थितमासीत्, पदेन उपस्थापितमासीत्। अत्र तु तादृश अर्थः उत्कर्षबोधकः कोऽपि शब्दः नास्ति। अतः पूर्वोक्त प्रकारेण पूर्वोक्त अधिकरणे यथा स्तुतिः प्रतिपादिता तद्वत् प्रतिपादयितुं न शक्यते। वायुर्वैक्षेपिष्टा इत्यादिषु यथा वा प्राशस्त्यं प्रतिपादितं तथा वा अत्र प्राशस्त्यं बोधयितुं न शक्यते। तस्मात् गुणविधित्वमेव, अर्थात् प्रस्तरशब्देन प्रस्तरकार्यं लक्षयित्वा तदुद्देशेन यजमानः विधीयते, कर्तृरूपगुणविधायकत्वमेव अत्र इति पूर्वपक्षे प्राप्ते सिद्धान्तः उच्यते। गो महिषयोः इव अर्थभेदस्य अत्यंत प्रसिद्धत्वात् नामत्वं न युक्तम्। आदौ प्रथम पूर्वपक्षस्य खण्डनं क्रियते। प्रथम पूर्वपक्षे किमुक्तं? यजमान शब्दः प्रस्तर शब्दस्य नामधेयम् अथवा प्रस्तरस्य नामधेयम् अथवा प्रस्तर शब्दः वा यजमानस्य नामधेयम् इत्युक्तम्। कथञ्चिदपि अत्र न सम्भवति। उद्भिदाय चेत पशुकामः इत्यत्र अस्माभिः उद्भिद शब्दस्य कर्मनामधेयत्वं निरूपितं। कथमित्युक्ते उद्भिद शब्दस्य प्रसिद्धः अर्थः लोके कश्चन नास्ति। यौगिकवृत्त्या अस्माभिः यागपरत्वं सम्पादितं, प्रसिद्धार्थबोधकत्वं तस्य नास्ति इति कृत्वा
तद्वद् अत्र वक्तुं न शक्यते। कुतः यजमानशब्दस्य लोके प्रसिद्धः अर्थः वर्तते, एवं प्रस्तरशब्दस्यापि कश्चन अर्थः प्रसिद्धः वर्तते। उभयोः कथञ्चिदपि नामधेयत्वं न युज्यते, परस्परं सामानाधिकरण्यं नैव घटते। कुतः यजमानशब्दस्य अर्थः अन्यः, प्रस्तरशब्दस्य अर्थः अन्यः, प्रसिद्धः कोऽपि वर्तते। अतः उभयोः अत्यन्तं विरुद्धार्थयोः सामानाधिकरण्यं कथञ्चिदपि नोपपद्यते। अतः उद्भिदायजेत इति दृष्टान्तः अत्र विषमः वर्तते इति सिद्धान्ती प्रथमपूर्वपक्षं खण्डयति। पश्यन्तु, गोमहिषयोः इव अर्थात् अनयोः भेदः लोके अत्यन्तं प्रसिद्धः, कथञ्चिदपि उभयोः ऐक्यं नैव सम्भवति। गोमहिषयोः इव अर्थभेदस्य अत्यंत प्रसिद्धत्वात् नामत्वं न युक्तम्। तथा च प्रथमपूर्वपक्षः अत्र खण्डितः भवति। गुणपक्षे तु अर्थात् प्रस्तरोद्देशेन प्रस्तरलक्षितकार्योद्देशेन यजमानः विधीयते कर्तृत्वेन इति पक्षे तु किं भवति? प्रस्तरकार्ये यजमानः विहितः चेत् प्रस्तरेण यद्यत् कार्यं कर्तव्यं तत् कर्तुं सः समर्थः भवति, तत्र क्लेशो नास्ति। परन्तु अन्ते प्रस्तरस्य कीदृशी प्रतिपत्तिः क्रियते, ज्ञायते वा? कार्यसमाप्त्यनन्तरं प्रस्तरस्य का गतिर्भवति? किम्? अग्नौ प्रक्षेपः। अग्नौ प्रक्षेपः क्रियते। तर्हि प्रस्तरकार्ये यजमानः विहितः चेत् प्रस्तरेण यद्यत् कार्यं कर्तव्यं तत्सर्वं कृत्वा तदनन्तरं किं कर्तव्यम्? अग्नौ तस्य प्रक्षेपः कर्तव्यः भवेत्। इदं तु नैव युज्यते, नैव अङ्गीकर्तुं शक्यते। कर्मणः भङ्गः भवेत्, धर्मिनाशः भवति। तदेव अत्र उच्यते। पश्यन्तु, अग्नौ प्रहरणस्य प्रस्तरकार्यत्वात् यजमाने प्रहृते सति कर्मलोपः स्यात्, धर्मिबाधः एव। तस्मात् अत्र किं क्रियते तर्हि? प्रस्तरः यः विधेयः वर्तते, वस्तुगत्या अत्र यो किम् अस्ति अत्र उत्तरं बर्हिषः प्रस्तरगुं साधयति इति वाक्येन प्रस्तर आसादनं विधीयते। तत्र प्रस्तरः एव विधेयः भवति। तादृशस्य विधेयस्य प्रस्तरस्य स्तुतिः क्रियते। पश्यन्तु, विधेयः यः प्रस्तरः सः यजमानशब्देन स्तूयते। अर्थात् यजमानेन यत् कार्यं क्रियते तादृशकार्यकारी वर्तते अयं प्रस्तरः इति स्तूयते। किमिव? सिंहो यथा सिंहो देवदत्तः इत्यत्र सिंहगुणेन अर्थात् सिंहगतगुणेन, सिंहे विद्यमानगुणेन, केन गुणेन? शौर्यादिना उपेतः देवदत्तः यथा वा सिंहशब्देन स्तूयते, तद्वत् यजमानगुणेन, यजमानगुणः नाम अत्र कः अस्ति? प्रस्तरे विद्यमानः इत्युक्ते यजमानः अपि सृगादिधारणं करोति होमकाले। साक्षात् यद्यपि तस्य कर्तृत्वं बहुषु नास्ति, प्रायशः अध्वर्युना एव क्रियते, एवं किल? क्वचित् अध्वर्युना सह यजमानस्यापि होमकर्तृत्वं वर्तते। तादृशस्थले यजमानस्य सृगादिदण्डधारणं वर्तते किल? तर्हि यजमानगतगुणः इत्युक्ते सृगादिधारणं। तादृश धारण सजातीय धारणं प्रस्तरेणापि क्रियते। यथा देवदत्ते सिंहगत शौर्यादि गुणसत्त्वम् अस्ति इति कृत्वा स्तूयते सिंहशब्देन सः देवदत्तः, तद्वत् अधुना प्रस्तरः स्तूयते। कथं? यजमानेन यत् क्रियते तादृश कार्यं करोति अयं प्रस्तरः, सृगादिधारणम्।
अतः यत्र अध्वर्युना सह यजमानः अपि कार्यं करोति तत्र अवश्यं तेन किञ्चित् धार्यते एव, सृगादिधारणं क्रियते एव, तदादाय अत्र स्तवः क्रियते। पश्यन्तु, तथा यजमानगुणेन, यजमानगुणेन इत्युक्ते मया किमुक्तं, याग किं सृगादिधारणम् इत्युक्तं, तद्वदेव तत् किमस्ति, सृगादिधारणं यागसाधनत्वं तत्र वर्तते इत्यर्थः। तदेव अत्र उच्यते, यागसाधनत्वेन युक्तः प्रस्तरः, यथा वा यजमानः यागसाधनं सृगादिधारणद्वारा तद्वदेव प्रस्तरोऽपि सृगादिधारणद्वारा यागसाधनं भवति इति सजातीयगुणः प्रस्तरे वर्तते। यजमाने विद्यमानगुणसजातीयगुणः प्रस्तरे अस्ति। तथा यजमानगुणेन यागसाधनत्वेन युक्तः प्रस्तरः यजमानशब्देन स्तूयते। तर्हि पूर्वाधिकरणे यथा उक्तम् अष्टाकपालादिशब्दानां स्थावकत्वम् इति, तद्वदेव अत्रापि यजमानशब्दस्य स्थावकत्वं, प्रस्तरस्थावकत्वम् अत्र निरूपितम् इति कृत्वा अत्र एतेषां शब्दानां स्थावकत्वं सिद्धम्। एवमेव यजमानः एककपालः, यजमान एककपालः इति वर्तते किल, तत्रापि एककपालः इत्यस्य स्तवः एव, यजमानशब्देन स्तुतिः एव इति कृत्वा यजमान एककपालः इत्यादिषु अपि एवमेव द्रष्टव्यम् इति एतावता इदम् अधिकरणम् अत्र समाप्यते। अद्य वयम् अत्रैव समापयामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म, तस्मै श्री गुरवे नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे, यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्।